ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृत गीता श्रवणाय सर्वेषां स्वागतम्। वयमिदानीं सप्तदशाध्यायं भगवद्गीतायाः सप्तदशाध्यायं पठामः। तत्र सप्तदशाध्याये पञ्चविंशतितमश्लोकः पठितः। इदानीं त्रयः श्लोकाः अवशिष्टाः। अन्तिमश्लोकत्रयम् अवशिष्टमस्ति। षड्विंशतितमश्लोकादारभ्य अष्टाविंशतितमश्लोकपर्यन्तं श्लोकत्रयम् इदानीम् अवशिष्टमस्ति। तत्र विषयः कः? कश्चित् अस्मादृशानां मनुष्याणां विषये एव अत्र प्रस्तावः। वयं तु शास्त्रं न जानीमः, शास्त्रविधिं न जानीमः, परन्तु किञ्चित् काचिदिव श्रद्धा वर्तते, काचित् श्रद्धा वर्तते। अतः श्रद्धावशात् किमपि कार्यं कर्तुम् उद्युक्ताः वयं सर्वे अपि। इदानीं कर्म तत्र यत्किञ्चित् वैगुण्यं भवति कर्मणि। यदा कर्म कुर्मः, कर्मानुष्ठानं कुर्मः, तदानीं किं भवति? शास्त्रविधिं न जानीमः, मन्त्र उच्चारणम् इत्यादि किमपि न जानीमः, किमपि वैगुण्यं भवति, किञ्चित् वैगुण्यं भवति, परन्तु श्रद्धा वर्तते। तावता मनुष्यः दण्डनीयः वा इति प्रश्नः। तावता मनुष्यः अनन्तरं ज्ञानमार्गे अवस्थातुं, ज्ञानमार्गे प्रवेष्टुं सम्पूर्णतया तत्र अनधिकारी भवेत् वा इति अत्र प्रश्नः। यदि श्रद्धया करोति चेत् वैगुण्यस्य अपसरणार्थं, यद्यपि वैगुण्यं वर्तते तथापि तस्य वैगुण्यस्य अपसारणं करणीयं, वैगुण्यस्य परिहारः करणीयः, साद्गुण्यं प्राप्तव्यं। श्राद्धादीनां समये अपि तत्र ब्राह्मणाः पृच्छन्ति, सर्वं सम्पन्नम् इति ते वदन्ति, सर्वं सुसम्पन्नम् इति ते वदन्ति। अर्थात् एतत् कर्म सम्यक् कृतं, सम्यक् आचरितम् इति तेषाम् अभिप्रायः। अतः साद्गुण्यसम्पादनाय किं करणीयम् इति श्रीकृष्णः वदन् किं वदति? ओम तत् सत् इति त्रयः शब्दाः सन्ति, ब्रह्मवाचकाः शब्दाः। एतेषाम् उपयोगेन, एतेषां विनियोगेन कर्म साद्गुण्यं भवति इति श्रीकृष्णः इदानीं वदन् अस्ति। अत्र एतावत्पर्यन्तम् ओङ्कारविषये उक्तं, तत् विषये उक्तम्। इदानीं सत् इति शब्दस्य विषये श्लोकद्वयं वर्तते। सत् विषये षड्विंशति सप्तविंशतितमश्लोकयोः सत् इत्यस्य शब्दस्य विषये श्रीकृष्णः वदति। इदानीं श्रीनिवासः कृपया पठतु। तथैवाचार्य। सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते। प्रशस्ते कर्मणि तथा सच्छब्दः पार्थयुज्यते। सद्भावे एक एव शब्दः, साधुभावे च सत् इति एतत् प्रयुज्यते। सत् इति एतत् प्रयुज्यते। सद्भावे साधुभावे च प्रशस्ते कर्मणि तथा, प्रशस्ते कर्मणि तथा सत् शब्दः पार्थ युज्यते। युज्यते इत्युक्ते प्रयुज्यते। प्रथमवाक्ये प्रयुज्यते इत्युक्तम्, अनन्तरवाक्येपि प्रयुज्यते इत्येव, प्राइत्येकेवलम् उपसर्गः एव। इदानीं सत् इति शब्दः कुत्र प्रयुज्यते इति? सद्भावे एकं, साधुभावे द्वे, प्रशस्ते कर्मणि इति त्रीणि अथवा त्रयः विषयाः तत्र उक्ताः। सद्भावः इति शब्दस्य अर्थः कः? सद्भावः इत्यत्र शङ्कराचार्याः वदन्ति। शङ्कराचार्याणां भाष्यं प्रथमं पश्यामः। सद्भावः असतः सद्भावे, सन् शब्दः, सन् घटः, सन् पटः इत्यादीनां विषये वयं कुत्र दृष्टवन्तः? द्वितीयाध्यायस्य षोडशश्लोकः वर्तते। द्वितीयाध्याये षोडशश्लोकः, नासतो विद्यते भावो नाभावो विद्यते सतः इत्यस्य श्लोकस्य व्याख्यायां वयं दृष्टवन्तः। किं? शङ्कराचार्याणां भाष्ये
तत्र सत् असत् इति शब्दयोः अर्थविषये उक्तवन्तः शङ्कराचार्याः। सत् इत्युक्ते सत् इत्युक्ते परमात्मवाचकं, त्रिकालाबाध्यं सत्यं। त्रिकालाबाध्यम् इत्युक्ते भूत भविष्यत् वर्तमानकालेषु सर्वदा सर्वदा वर्तमानं यदस्ति तदेव सत् इति तत्र उक्तं खलु। अत्र सत् इति संघटः। संघटः यदा वयं किमपि वस्तु पश्यामः, सन् घटः, सन् पटः, सन् हस्ति, अथवा सत् वस्तु। सन् इति पुंलिङ्गशब्दः, सत् इति नपुंसकलिङ्गशब्दः, सती इति वदामः चेत् स्त्रीलिङ्गशब्दः भवेत्। सती नारी, सन् पुरुषः, सत् कर्म इत्येवं। सत् कर्म, सन् पुरुषः, सती नारी इति सत् शब्दस्य त्रिषु लिङ्गेषु अपि एवं भवति खलु। एवं सन्घटः सन्पटः इति वर्तते। अत्र व्याख्या किम् अस्ति इत्युक्ते, असतः यत् पूर्वं न आसीत्, असतः किम्, असतः सद्भावे अर्थात् एतावत्पर्यन्तं न आसीत्, इदानीम् उत्पन्नमस्ति। एतावत्पर्यन्तं नासीत्, इदानीम् उत्पन्नमस्ति। उदाहरणं किम् इत्युक्ते, अविद्यमानस्य पुत्रस्य जन्मनि इति ते वदन्ति। अविद्यमानस्य पुत्रस्य इत्युक्ते एतावत्पर्यन्तं पुत्रः विद्यमानः नासीत्, इदानीं प्रसवः जातः, इदानीं पुत्रजन्म अभवत्, इदानीं सः जायते जायते, अस्ति, अस्तित्वं प्राप्नोति। यदा गर्भे वसति तदा तूष्णीं जायते इति वदामः। यदा अस्तित्वं प्राप्नोति, मनुष्य अस्तित्वं प्राप्नोति, अस्ति इति वदामः। अस्तित्वं, सद्भावः इत्युक्ते अस्तित्वं। कस्य अस्तित्वम् इत्युक्ते, कस्यापि उत्तमस्य उत्तमस्य किम् अस्तित्वम् इति चिन्तयन्तु। उदाहरणतया कश्चित् रोगः वर्तते, रोगः नूतनतया गच्छति, तदा सत् इति न वदामः। अत्र पुत्रविषये कस्मात् कारणात् इत्युक्ते, पुत्रप्राप्तिः अपि सत् विषयः। सद्विषयः इत्युक्ते पुत्रप्राप्तिः कस्मात् कारणात् इत्युक्ते, धर्मस्य अनुष्ठान धर्मस्य सन्तानवृद्ध्यर्थम् इति वदामः खलु। यदा विवाहः क्रियते, अग्रे गत्वा विवाहः अपि, विवाहस्य प्रस्तावः अपि शङ्कराचार्याः आनयन्ति। तत्र विवाहः कस्मात् कारणात् क्रियते इत्युक्ते, धर्मसन्तानप्राप्त्यर्थम् इति शब्दः वर्तते तत्र विवाहमन्त्रेषु। संकल्पे धर्मसन्तानसिद्ध्यर्थं, धर्मसन्तानप्राप्त्यर्थम् इति। धर्मसन्तानप्राप्ति इत्युक्ते धर्मस्यापि सन्तानं भवेत् इति। धर्मः अहम् अनुतिष्ठामि, यदि अहं पुत्रं न प्राप्नोमि चेत् तत्र धर्मस्य अनुष्ठानं स्थगितं भवति। यदा अहं विवाहितो भूत्वा पुत्रं प्राप्स्यामि चेत्, तदा मम पुत्रः अपि करोति चेत् तदानीं धर्मस्य अनुष्ठानं भवति, धर्मस्य सन्तानं भवति। न केवलं मम सन्तानम्, अपि तु धर्मस्य सन्तानमपि भवति इत्येवं। सोऽपि अनन्तरं पुत्रान् प्राप्य, पुत्रान् अथवा पुत्रीः वा प्राप्य, तेषाम् अथवा तासां रूपेण यदि धर्मस्य अनुष्ठानं करोति चेत् तत्र धर्मसन्तानं भवति इति अत्र विषयः खलु। अत एव पुत्रप्राप्तिः इति उत्तमः विषयः इति। पुत्रप्राप्तिः उत्तमः विषयः। अत एव यदा पुत्रः जायते, अग्रे गत्वा सः किं भविष्यति, कथं भविष्यति इति वयं न जानीमः, परन्तु जन्म भवति, तदानीं सर्वे गत्वा आशीर्वादान् वदामः तत्र। उत्तमः उत्तमः भवतु, सम्यक् पठतु, सम्यक् उत्तमो जनः भवतु इति वयं सर्वे तत्र गत्वा आशीर्वादान् वदामः। किम् तेषु सन्दर्भेषु सत् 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 इति वक्तव्यं भवति। सत् भावे, यत् असतः सद्भावे एतावत्पर्यन्तं नासीत्, परन्तु इदानीं जन्म अभवत् इति। अन्ये व्याख्याकारः अपि लिखितवन्तः, यथा शङ्करानन्दमहाशयाः। सत् इति शब्देन परमात्मा उच्यते खलु। परमात्मा इत्युक्ते सर्वत्र वर्तमानं ब्रह्म। अतः सर्वेषु पुरुषेषु, सर्वेषु रूपेषु भगवान् वर्तते अथवा परमात्मा वर्तते इति भावः। यदा अर्थात् आस्तिक्यभावः, आस्तिक्यभावः इत्यपि एकः अर्थः व्याख्याकारैः, अन्यैः व्याख्याकारैः दत्तः। तदपि वयं ग्रहीतुं अङ्गीकर्तुं शक्नुमः। सद्भावे, अनन्तरं च साधुभावे।
साधुभावः इत्युक्ते किम्? अत्रापि शङ्कराचार्याणां भाष्ये एवं वर्तते, साधु इत्युक्ते उत्तमः पुरुषः इति। अयं साधुजनः इति वदामः चेत् अयं साधुजनः, ही इस् ए जेण्टल्मन् इति आङ्ग्लभाषायां साधु साधुवृत्तः अर्थात् वेरि पर्सन् आफ् गुड् क्यारेक्टर् इति वदामः साधुवृत्तः। अत्र शङ्कराचार्याणां भाष्ये तथा साधुभावे च असद्वृत्तस्य असाधोः सद्वृत्तता साधुभावः इति। असद्वृत्तस्य असाधोः सद्वृत्तता साधुभावः अर्थात् एतावत्पर्यन्तं साधुवृत्तः न आसीत् अयं मनुष्यः। एतावत्पर्यन्तम् इतस्ततः भ्रमन् आसीत्, इतस्ततः अन्यानि कर्माणि कुर्वन् आसीत्, परन्तु इदानीं दैववशात् सन्मार्गे प्रविष्टः। यथा बहवः बहुषु अस्मासु अपि एवं भवति खलु। अन्यं कुत्र यत्र कुत्रचित् भ्रमित्वा यत्र कुत्रचित् कार्याणि कृत्वा अनन्तरं च वार्धके वार्धके निवृत्तीनाम् इतिवत् वार्धके अस्माकं ग्रन्थानां विषये चिन्ता आगमिष्यति, अस्माकं किं संस्कृतेः विषये चिन्ता भवति। अस्माकं ग्रन्थान् पठित्वा यत्किमपि किञ्चित् ज्ञातुं शक्नुमः, ज्ञातुम् इच्छामः, अथवा गुरून् प्रति गत्वा तत्र किमपि अध्ययनं कर्तुम् इच्छामः, एवं भवति खलु। अर्थात् पूर्वं साधुवृत्तः न आसीत्, परन्तु इदानीं साधुवृत्तः जातः इति। इदानीं साधुवृत्तः जातः। अर्लियर् हि वास् नाट् ए जेण्टल्मन्, नौ ही इस् इन् आन् द गुड् पात् इति। साधनमार्गे वर्तते इदानीं साधनमार्गे वर्तते इति। दैववशात् केनापि कारणेन दैववशात् एवं भवति खलु। एवं सद्भावे साधुभावे च एवं भवति चेदपि सत् सत् उत्तमम् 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 इत्येव वयं वदामः। परमात्मनः किम् आशीर्वादः भवतु इत्येवं वयं वदामः। सद्भावे साधुभावे च सद् इत्येतत्, सत् इति अयं शब्दः प्रयुज्यते। सत् इति शब्दः तत्र प्रयुज्यते, अर्थात् युज्यते। युज्यते इत्युक्ते इट् इस् अप्रोप्रियेट् टु से, अप्रोप्रियेट्। युज्यते इत्युक्ते इट् इस् अप्रोप्रियेट्, इट् इस् फिटिङ्ग् इत्येव। अनन्तरं च प्रशस्ते कर्मणि, प्रशस्तं कर्म इत्युक्ते किम्? किमपि उत्तमं कर्म, उत्तमं कर्म, उत्तमानि कर्माणि अनेकानि सन्ति खलु। काम्यकर्माणि विहाय अनेकानि अनेकानि उत्तमानि कर्माणि सन्ति। यथा अस्माकं नित्यकर्माणि अपि उत्तमकर्माण्येव। नित्यकर्मसु पञ्चमहायज्ञाः इति सन्ति। देवयज्ञः, पितृयज्ञः, स्वाध्याययज्ञः इत्यादि यज्ञाः सन्ति खलु। अनुदिनं यत्किञ्चित् यज्ञस्य यज्ञानुष्ठानं नाम किं? न केवलं देवतार्चनम्, अपि तु स्वाध्याययज्ञः अपि, अर्थात् किमपि भाष्यं स्वीकृत्य तत्र भाष्यस्य अध्ययनम् इत्यादिकं। न केवलं भाष्यस्य, अपि तु वेदस्य इति पूर्वम् उक्तं, परन्तु इति वेदस्य अध्ययनम् इत्युक्ते वेदभाष्यस्यापि अर्थं ज्ञात्वा पठनीयः खलु। एवं प्रशस्तं कर्म, किं प्रशस्तं कर्म इत्यत्रापि शङ्कराचार्याः उदाहरणं ददति। प्रशस्ते कर्मणि विवाहादौ च इति ते लिखन्ति। विवाहादौ, विवाहः कस्मात् कारणात् प्रशस्तः इत्युक्ते विवाहानन्तरं सः मनुष्यः किं भवति? गृहस्थः भवति। गृहस्थः एव अन्य किम् आश्रमीयाणां किम् अवष्टम्भः भवति खलु। अन्येषां सर्वेषामपि ब्रह्मचारिणां पोषकः गृहस्थः, सन्यासिनां पोषकः अपि गृहस्थः। कदाचित् वानप्रस्थाः भिक्षार्थं न अटन्ति। वानप्रस्थाः एकत्र स्थित्वा अरण्येषु वा सेक्लूडेड् प्लेसस् इति वा, पूर्वस्मिन् काले अरण्येषु इति वदन्ति स्म, परन्तु इदानीम् अरण्यानि कुत्र सन्ति? सेक्लूडेड् प्लेसस्, यत्र यत्र स्वकीये प्रकोष्ठे एव, स्वकीयं प्रकोष्ठमेव अरण्यं, यत्र रणं न भवति, यत्र शब्दाः न भवन्ति, तदेव अरण्यं खलु। एवं गृहस्थाश्रमस्य गृहस्थस्य धर्मः कः इत्युक्ते ब्रह्मचारिणां पोषणम्, एवमेव सन्यासिनां पोषणम् एवम् आसीत्। कतिभ्यः वर्षेभ्यः प्रागपि एवम् आसीत्, परन्तु इदानीं शनैः शनैः अदृश्यम् अदृश्यं गच्छति। शनैः शनैः अदृश्यं प्राप्नुवन् अस्ति। अदृश्यतां प्राप्नुवन्ति अस्ति।
सः आचारः प्राप्नुवन् अस्ति, अदृश्यतां प्राप्नुवन् अस्ति इति। अर्थात् इट् इस् स्लोलि अण्ड् स्लोलि डिसपियरिङ्ग् इति। इदानीन्तनकाले सन्यासिनः भिक्षार्थिनः कति जनाः सन्ति? सम्पूर्णे हैदराबाद् नगरे द्वित्राः एव सन्ति, एतादृशाः जनाः द्वित्राः एव सन्ति। एवमेव अन्यः पట్టणेषु प्रान्तेषु ग्रामेषु इत्यपि एवमेव भवेयुः इति। इदानीन्तनकाले अत्यन्तं विरलाः सन्ति तादृशाः महान्तः सन्यासिनः, ये भिक्षां स्वीकृत्य एव जीवनं यापयन्ति। तादृशाः अत्यन्तं विरलाः सन्ति। परन्तु पूर्वस्मिन् काले साधारणतया एवमासीत्। ब्रह्मचारिणः, ब्रह्मचारी इत्युक्ते भिक्षार्थं गच्छति स्म, अनुदिनं भिक्षार्थं गच्छति स्म। परन्तु इदानीन्तनकाले ब्रह्मचारिणः शून्यमेव, शून्यप्रायमेव। भिक्षाटनार्थं गमनमिति शून्यप्रायमेव। परन्तु पूर्वस्मिन् काले एवमासीत्। अतः एव श्रीकृष्णः वदति प्रशस्ते कर्मणि। विवाहः इत्युक्ते प्रशस्तं कर्म। अन्य ब्रह्मचारिणां पोषणं, सन्यासिनां पोषणम् एकत्र एवमेव, पुत्र प्रसवः इत्यादि कर्म अपि आसीत्। अनन्तरं च पुत्रप्राप्तिः, यथा मया उक्तम् इदानीं, धर्म सन्तानार्थमिति, धर्मस्य अनुष्ठानार्थं, धर्मस्य किं धर्मपरम्परा भवेत् इति कारणादपि विवाहः इति उत्तमं कर्म इति उक्तम्। प्रशस्ते कर्मणि तथा न केवलं तत्, परन्तु लोकसङ्ग्रहार्थं यत् यत् कर्म क्रियते, उत्तमाः यज्ञाः इत्यादि सर्वाणि कर्माण्यपि प्रशस्ते कर्मणि तथा। सत् शब्दः इत्युक्ते इदं कर्म सत्, इदं कर्म सत्, अयं मनुष्यः सत् सन्, अयं मनुष्यः सन्, अयं पुरुषः सत् इदं कर्म इत्येवं वक्तव्यमिति। सत् शब्दः पार्थ युज्यते, युज्यते इत्युक्ते प्रयुज्यते, अथवा सत् शब्दस्य विनियोगः क्रियते, प्रयोगः क्रियते इत्येवम्। अनन्तरश्लोकं पठतु श्रीनिवास। तथैव आचार्य। यज्ञे तपसि दाने च। यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते। कर्म चैव तदर्थीयं सदित्येवाभिधीयते। यज्ञे तपसि दाने च स्थितिः सत् इति च उच्यते, सदिति चोच्यते, सत् इति च उच्यते। कर्म च एव तदर्थीयं, तदर्थीयम् इति एक एव शब्दः, सत् इति एव अभिधीयते, अभिधीयते इत्युक्ते उच्यते इति। इदानीं स्थितिः, पूर्वस्मिन् श्लोके किमपि उत्तमः पुरुषः अथवा उत्तमः किं सन्दर्भः जायते, उत्तमः नायकः लभ्यते इति चिन्तयन्तु। उत्तमः पुरुषः जायते, उत्तमः नायकः लभ्यते। यदा अस्माकं देशे इदानीम् अस्माकं सर्वेषाम् अदृष्टवशात् उत्तमः नायकः वर्तते इत्येवं सन् पुरुषः, सन् अयं पुरुषः इति वयं वक्तुं शक्नुमः। एवमेव साधुभावे च, पूर्वम् असाधुः यः आसीत् इदानीं साधु जातः, एवमेव प्रशस्तं कर्म तेषु सन्दर्भेषु अपि वक्तुं शक्नुमः। अनन्तरं च यज्ञे स्थितिः, यज्ञे स्थितिः, तपसि स्थितिः, दाने स्थितिः इति सर्वत्र स्थितिः इति शब्दः सर्वत्र तत्र योजनीयः भवति। अर्थात् कः यज्ञे स्थितिः? यज्ञः इत्युक्ते चित्तशुद्ध्यर्थं यत् यत् कर्म क्रियते तत् तत् सर्वमपि यज्ञरूपेण। यदि वयं चतुर्थाध्यायं पठामः, गीतायाः चतुर्थाध्यायं पठामः, तत्र कश्चित् श्लोकः वर्तते खलु, द्रव्ययज्ञाः, तपोयज्ञाः, योगयज्ञास्तथा स्वाध्यायज्ञानयज्ञ इत्येवं ध्यानयज्ञाश्च इत्येवं श्लोकः वर्तते खलु। एवम् अनेकानि कर्माणि सन्ति। तानि कर्माणि सर्वाण्यपि चित्तशुद्ध्यर्थं कृतानि। तानि कर्माणि सर्वाण्यपि यज्ञशब्देन तत्र निर्दिष्टानि खलु। अत एव यज्ञं न यज्ञः इति चेत् उत्तमं कर्म, किमपि उत्तमं कर्म, लोकसङ्ग्रहार्थं क्रियमाणं कर्म, अथवा चित्तशुद्ध्यर्थमेव लोकसङ्ग्रहार्थम् ईश्वरार्पणबुद्ध्या क्रियमाणं कर्म इति वक्तुं शक्नुमः। एवं तत्र यज्ञः इति। परन्तु एकस्मिन्नेव दिने
अहम् उत्तमं कर्म करोमि, इदानीं श्राद्धसमये एव अहं दानं ददामि, अथवा कस्मिंश्चित् प्रदेशे एव अहं किमपि करोमि इति भवति चेत् एकस्मिन्नेव दिने अहं वेजिटेरियन् भविष्यामि, अन्ये दिनेषु अहं वेजिटेरियन् न भविष्यामि इति वा किमपि एवं भावना वर्तते चेत् यज्ञे अतः एवं न भवितव्यम्। अत एव श्रीकृष्णः वदति यज्ञे स्थितिः, दाने स्थितिः, तपसि स्थितिः। स्थितिः इत्युक्ते अवस्थानं, निष्ठा। यज्ञे निष्ठा, न केवलम् एकस्मिन् दिने अहम् उत्तमं कर्म करोमि, अन्य दिनेषु न करिष्यामि, न अन्य दिनेषु यथेच्छम् अहं प्रवर्तिष्यामि इति इति न भवेत् इति। यज्ञे स्थितिः। एवमेव यत्र यत्र अवकाशः भवति तत्र तत्र दानम् इत्यादिकमपि। उदाहरणतया दानमपि, दानविषये किम् उक्तं, क्षेत्र कस्मिंश्चित् क्षेत्रे उत्तमे पात्र कश्चित् उत्तमः पात्रः भवति तत्र इत्यादि सन्दर्भाः उक्ताः खलु। परन्तु एवम् एवम् अवश्यम् एवमेव भवितव्यम् इति न। अहं तस्मिन् दिने एव दानं दास्यामि, अन्ये दिनेषु न कदापि दास्यामि इति न भवतु। उदाहरणतया भवान् कानिचन फलानि गृहीत्वा गृहं प्रति मार्गे गच्छन् अस्ति इति चिन्तयन्तु। मार्गे कश्चित् दरिद्रः रुग्णः अथवा बालकः क्षुत्पीडितः दृश्यते। तदानीं कानिचन फलानि, द्वित्राणि फलानि तस्मै ददामः चेत् तदपि उत्तमं दानमेव। तदपि उत्तमं दानमेव, उत्तमः अवकाशः एव। एवं दाने स्थितिः, तपसि स्थितिः। एकस्मिन् समये एव अहं तपसि तिष्ठामि इति न। तपसि इति, तपसि अवस्थानम् अस्माकं स्वभावः भवतु। एवमेव यज्ञस्थितिः, यज्ञे अवस्थानं, यज्ञदृष्टिः अस्माकं सर्वेषु सन्दर्भेषु सर्वेषु कालेषु भवतु इति। अस्माकं स्वभावः भवतु, यज्ञदृष्टिः अस्माकं स्वभावः भवतु। एवमेव तपसि स्थितिः अथवा तपोनिष्ठा अस्माकं स्वभावः भवतु। एवं दाने निष्ठा, यत्र यत्र अवकाशः लभ्यते, यत्र यत्र अवसरः भवति, अवसरं पश्यामः, तदानीं यत्किञ्चित् स्वशक्त्यनुसारं वयं दातुं शक्नुमः। शक्तिम् अतीत्य दातव्यमिति न। शक्तिं दृष्ट्वा एव, अस्माकं शक्तिं दृष्ट्वा यत्किञ्चित् दातुं शक्नुमः। एवं दाननिष्ठा भवतु इति अत्र विषयः। अस्माकं स्वभावस्य अस्माकं स्वभावस्य परिवर्तनम् अस्मिन् श्लोके अपेक्षितमस्ति। अस्माकं स्वभावस्य परिवर्तनम् इत्युक्ते कदाचित् यज्ञः, कदाचित् दानं, कदाचित् तपः इति न। यज्ञः इति तव स्वभावः भवतु, यज्ञदृष्टिः। एवमेव तपः इति दृष्टिः तव स्वभावः भवतु। तपसः विषये श्लोकाः दृष्टवन्तः खलु वयं। 6 श्लोकाः दृष्टवन्तः। वाचिकं तपः, कायिकं तपः इति, सात्विकं तपः, तामसं तपः इति इत्यादीनि 6 विधानि तपांसि तत्र दृष्टानि खलु। यतः तपः इति, उत्तमं तपः अस्माकं स्वभावः भवतु। दानदृष्टिः अथवा दाननिष्ठा अस्माकं स्वभावः भवतु इति श्रीकृष्णस्य उद्देशः अत्र। यज्ञे तपसि दाने च स्थितिः सत् इति च उच्यते। एवं भवति चेत् सत् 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 इति अत्र वक्तुं शक्नुमः। कर्म च एव तदर्थीयं, तदर्थीयम्। अत्र तत् शब्देन परमात्मा इति स्वीकृतः। तत् इति शब्देन परमात्मा। तदर्थीयं कर्म इत्युक्ते परमात्मविषयकं कर्म, अर्थात् तत् प्राप्त्यर्थं कर्म। अत्र शङ्कराचार्याणां भाष्यं पश्यामः चेत् ईश्वरार्थीयं कर्म चैव तदर्थीयं यज्ञदानतपोर्थीयं। तदर्थीयम् इत्युक्ते यज्ञदानतपांसि सर्वाणि स्वीकृत्य तत् इति वक्तुं शक्नुमः। अथवा ईश्वरार्थीयं, यज्ञः इत्यपि ईश्वरार्थः एव। ईश्वरः इत्युक्ते कः अर्थः? सर्वत्र परिदृश्यमानं जगत्, परिदृश्यमान जनाः, परिदृश्यमानाः जनाः सर्वेपि परमात्मरूपाणि एव खलु। जनाः इति वा जन्तवः इति वा सर्वाणि भूतानि परमात्मनः रूपाण्येव। अत एव परमात्मा दृष्ट्या इत्युक्ते सर्वेषु मनुष्येषु सर्वेषु प्राणिषु यदा वयम् ईश्वरदृष्टिं, यदा वयम् अस्माकं मनसि भवति ईश्वरदृष्टिः भवति, तदानीं तेषामर्थे क्रियमाणं कर्म तदर्थीयं कर्म इति भवति। अत्र शङ्कराचार्याः एवं लिखन्ति,
यज्ञदानतपोर्थीयम् अथवा ईश्वरार्थीयम् ईश्वरार्थीयम् लोके लोकानां जनानां विषये यत् कर्म क्रियते तदेव ईश्वरार्थं कर्म अपि ईश्वरः इति अन्यत्र कुत्र नास्ति ईश्वरार्थीयम् इत्युक्ते यत् यत् रुग्णानां विषये क्रियते यद्यत् पीडितानां विषये क्रियते तत् कर्म सर्वमपि ईश्वरार्थीयं कर्म इति ईश्वरार्थीयम् इत्येतत् सत् इत्येव अभिधीयते इति एवं यज्ञदानतपादिकर्म असात्विकं विगुणमपि श्रद्धापूर्वकं ब्रह्मणः विधानत्रयप्रयोगेण सात्विकं सम्पादितं भवति इति शङ्कराचार्याः लिखन्ति यद्यपि वयम् अनुष्ठानविधानं न जानीमः यद्यपि वयं वेदं च शास्त्राणि च न जानीमः प्रयोगविधिं न जानीमः तथापि श्रद्धा भवति चेत् श्रद्धा एव श्रद्धा पत्नी इति वदन्ति यजमानः श्रद्धा पत्नी मनुष्यः यः कश्चित् किमपि कर्म करोति सः यजमानः इति कथ्यते तस्य पत्नी का इत्युक्ते पत्नी श्रद्धा एव पत्नी इत्येव एवं श्रद्धा यदि भवति चेत् अस्माकं यद्यपि यत्किञ्चित् वैगुण्यं वर्तते कर्मणि अस्माकं कर्मणि वैगुण्यस्य परिहारः भवति वैगुण्यस्य अपसरणं भवति इति तत्र विषयः कर्म च एव तदर्थीयम् इत्युक्ते तत्कृते अर्थः इत्युक्ते प्रयोजनं तदर्थः इत्युक्ते तत् प्रयोजनं तदेव प्रयोजनं यत्र इति तदर्थमिति तदर्थीयम् इति कर्म तदर्थीयं कर्म इति तदर्थीयम् इति कस्मात् कारणात् कर्म इति नपुंसकलिङ्गशब्दः इति कारणात् तदर्थीयं कर्म एवम् अनन्तरश्लोकं पठतु श्रीनिवास तथैव आचार्य। अश्रद्धया हुतं दत्तम् अश्रद्धया हुतं दत्तं ततस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च तत्प्रेत्य नो इह। अश्रद्धया हुतं दत्तं तपः तप्तं कृतं च यत् असत् इति उच्यते हे पार्थ न च तत् प्रेत्य नो इह इति पदविभागः अतः किम् अश्रद्धया यत् यानि यानि कर्माणि क्रियन्ते तानि कर्माणि सर्वाण्यपि असत् इति अत्र सङ्ग्रहेण अर्थः अश्रद्धया अत्र किं दृष्टं एतावत्पर्यन्तं किं दृष्टं पूर्वश्लोकेषु किं दृष्टं मनुष्यः यद्यपि कर्माणां विधिं न जानाति परन्तु श्रद्धया करोति श्रद्धया करोति वैगुण्यं वर्तते चेदपि सर्वं तत् सत् इति शब्दानां प्रयोगेण तेषां किं भवति वैगुण्यस्य परिहारः भवति इति दृष्टम् इदानीं मनुष्यः श्रद्धया न करोति अश्रद्धया करोति परन्तु कर्माणि करोति अश्रद्धया करोति परन्तु कर्माणि करोति केनचित् कारणेन कश्चित् वदति कश्चित् पश्यति मां निन्देत् इति कारणात् वा अतः शिष्टाः निन्देयुः इति कारणात् वा केनापि कारणेन सः अश्रद्धया एव कर्माणि करोति अश्रद्धया करोति अश्रद्धया ददाति अश्रद्धया एव आहुतिं ददाति हुतं दत्तं तपः तप्तम् इत्यादि कर्माण्यपि तदानीं किं भवति तदानीं तत्सर्वमपि असत् असत् इत्युक्ते संथिङ्ग् विच् इस् किं तद् किमपि फलं न ददाति इत्येव सत् इति यदा वदामः तस्य फलं भवति असत् इति चेत् न च तत् प्रेत्य नो इह इत्युक्ते प्रेत्य इत्युक्ते मरणानन्तरमपि यदा किमपि कर्म सत् इति उच्यते तदानीं किं कर्म सत् पुण्यप्राप्तिः भवति अथवा चित्तशुद्धिः भवति चित्तशुद्धिः भवति चेत् अत्रैव इह इह इत्युक्ते अस्मिन् जन्मनि एव अस्मिन् लोके एव अस्मिन् जन्मनि एव ज्ञानचित्तप्राप्तिं प्राप्य ज्ञानमार्गे स्थातुम् अधिकारः भवति परन्तु अत्र अस्मिन् सन्दर्भे यदा अश्रद्धया किमपि कर्म करोति तदानीं किं भवति तत्र ज्ञानप्राप्तेः अधिकारः अपि न अधिकारमपि न प्राप्नोति मनुष्यः एवं तस्य स्थितिः एवं भवति तदेव पश्यामः अश्रद्धया
एवञ्च अश्रद्धा इत्युक्ते अनादरपूर्वकम् अनादरपूर्वकं कर्माणि करोति परन्तु अनादरपूर्वकं करोति। हुतं दत्तं अश्रद्धया दत्तम् अश्रद्धया हुतं किमपि तत्र पुरोहितः यत्किञ्चित् वदति ओके आहुतिः दातव्यम् इति दातव्यम्। ओके धनं किञ्चित् यत्किञ्चित् दानं दक्षिणा दातव्या इति कारणात् किमपि दानं ददाति परन्तु अश्रद्धया ददाति। तपः तप्तं कृतं च यत् शङ्कराचार्याणां भाष्ये स्तुति नमस्कारादि इति लिखन्ति। यदा किमपि दानं दीयते तदानीं सम्यक् नमस्कृत्य प्रणम्य अथवा विनयेन दातव्यं भवति खलु। सम्पूर्णतया अविनयप्रदर्शनेन अनादरदृष्ट्या किमपि इच्छति ऐ ते अत्र तव दक्षिणा तत्र अस्ति स्वीकरोतु इति। तत्र तव दक्षिणा तत्र अस्ति स्वीकुरु तत्र स्थापितमस्ति स्वीकुरु स्वीकृत्य गच्छन्तु इति यः कश्चित् वदति इदानीन्तन यजमानाः एवमेव भवन्ति। इदानीन्तनकाले आन्ध्रदेशे तत्र वार्ता पत्रिकासु वयं पश्यामः वार्ताः पश्यामः कुत्रचित् ग्रामेषु यदा अर्चकाः तत्र गच्छन्ति उदाहरणतया कतिभ्यः दिनेभ्यः प्रागेव एकस्मिन् ग्रामे तत्र ईस्ट् गोदावरी मण्डले एकस्मिन् ग्रामे कश्चित् पुरोहितः विवाहं कारयितुं तत्र गतवान्। तत्र केचन जनाः तस्य परिहासं कृत्वा तस्योपरि किं सर्वाणि वस्तूनि तस्योपरि क्षिप्त्वा तस्य शिरसि क्षिप्त्वा कुङ्कुमादि वस्तूनि वा अन्यानि वस्तूनि वा सर्वाण्यपि तत्रोपरि क्षिप्त्वा अपहास्यं कृतवन्तः। एवं एवं भवति। कस्मात् कारणात् भवति इत्युक्ते अत्र अनेकानि कारणानि सन्ति। अन्य धर्मीयाणां किं तत्र प्रचारः अपि वर्तते खलु। अन्यमतीयाः किं कुर्वन्ति अन्यधर्मीयाः इत्युक्ते अन्यधर्म स्थिताः जनाः ये किं प्रचारं कुर्वन्ति ते ब्राह्मणाः सर्वेपि भवतः सर्वानपि ते ते भवतां दमनं कृतवन्तः भवतः किं अत्यन्तं निकृष्टरूपेण भवतः उपरि आचरितवन्तः अर्थात् पीडितवन्तः इति वा भवतः सर्वानपि पीडितवन्तः इति भेदं जनयितुं वर्गयोः मध्ये भेदं जनयितुम् अयं ब्राह्मणवर्गः एते जनाः कुक्षिम्भराः परान्नभुजः परान्नभुजः इति शब्दः वर्तते एव परान्नं भुञ्जते इत्येव ते वदन्ति। एवं प्रचारकारणात् मनुष्याणां मनसि किं जायते अनादरः भवति। ब्राह्मणाः इत्युक्ते एते कुशुम्भराः दक्षिणां कृत्वा स्वीकृत्य गच्छन्ति। अत एव यजमानाः अपि इदानीन्तनकाले कथं वर्तन्ते इत्युक्ते तत्र दक्षिणां स्थापयित्वा "ओ, हे पन्तुलु तत्र अत्र तत्रास्ति स्वीकृत्य गच्छतु" इति इत्येवम् अनादरः भवति। अश्रद्धा भवति अनादरः भवति इति। एवम् अश्रद्धया हुतं च दत्तं च अविनयपूर्वकं दत्तं च तपः तप्तं च एवं कृतं च यत् कृतं कर्म स्तुतिनमस्कारादि विना अत्र शङ्कराचार्याणां भाष्येऽपि पश्यामः। अश्रद्धया तपः तप्तम् अश्रद्धयैव कृतं यत् स्तुतिनमस्कारादि एवं तूष्णीं वा तत्र गच्छतु गच्छतु इत्येवं वदन्ति जनाः इत्येवं वयं पश्यामः सर्वत्र पश्यामः। एवं तपः तप्तं कृतं चेत् असत् इत्युच्यते। असत् कस्मात् कारणात् असत् शङ्कराचार्याः लिखन्ति मत् प्राप्ति साधन मार्ग बाह्यत्वात् इति लिखन्ति। मत् प्राप्ति साधन मार्ग बाह्यत्वात् इत्युक्ते ये एतादृशं कर्म मत् प्राप्ति साधनं न भवति इति। मत् प्राप्ति साधनम् इत्युक्ते परमात्म प्राप्ति साधनं। परमात्म प्राप्ति साधनं किं चित्तशुद्धिः। परमात्म प्राप्तेः साधनं किम् इत्युक्ते चित्तशुद्धिः अनन्तरं च ज्ञानप्राप्तिः इत्येवं खलु। प्रथमं चित्तशुद्धिरेव नास्ति। अत एव मत् प्राप्ति साधन बाह्यत्वात् इति ते लिखन्ति। एतत् कर्म एतादृशं कर्म मत् प्राप्ति साधनं न भवति परमात्म प्राप्ति साधनं न भवति। अत एव
असत् असत् इति उच्यते इति व्याख्या व्याख्या तत्र वर्तते। असत् इत्युच्यते पार्थ, हे पार्थ, न च तत् प्रेत्य तस्य कर्मणः मरणानन्तरमपि किमपि फलं न भवति, अत्र इहलोके अपि फलं न भवति इति। एवम् अस्मिन् श्लोके अस्मिन् अध्याये किं दृष्टम् एतावत्पर्यन्तम् इत्युक्ते, मनुष्याः बहुभ्यः कारणेभ्यः शास्त्रं न जानन्ति। यथा कश्चित् इतः अमेरिकां गच्छति अथवा आस्ट्रेलियां गच्छति, अन्यत्र गच्छति, सः शास्त्रं न जा सः संस्कृतं न जानाति, शास्त्रं न जानाति, शास्त्रं ज्ञातुम् अवकाशः अपि तस्य नासीत् इति कारणात् तत्र गत्वा किमपि कर्म कुर्वन् अस्ति। परन्तु कस्मिंश्चित् काले कस्यचित् प्रभावेन केनापि प्रभावेण तस्मिन् श्रद्धा उत्पद्यते, तस्य मनसि श्रद्धा उत्पद्यते, श्रद्धया किमपि कर्म कर्तुम् इच्छति। इदानीं स एव इदानीं पूर्वम् असद्वृतः आसीत्, इदानीं सद्वृतः जातः, अत एव साधुभावे च इत्युक्तम्। एवं श्रद्धा यदा भवति तदानीं कर्माणि यथा यथा यथाशक्ति कर्माणि करोति, श्रद्धया करोति। एवं कुर्वन् किमपि फलं प्राप्नोति, चित्तशुद्धिं प्राप्नोति इति अत्र विषयः। केवलं मोक्षप्राप्त्यर्थं सर्वैः वेदाः अनुष्ठेयाः अथवा वेदाः ज्ञातव्याः इति नियमः नास्ति। चित्तशुद्धिरेव तत्र अपेक्षिता। वेदेषु यदुक्तम् अथवा उपनिषत्सु यदुक्तं तत् केनापि रूपेण यदि वयं प्राप्नुमः चेत्, इदानीन्तनकाले आधुनिकाः आचार्याः बहवः सन्ति, ते अपि उपनिषदाम् अध्यापनं कुर्वन्तः सन्ति। यथा अमेरिकादेशे अपि अनेके उत्तमाः आचार्याः सन्ति, आङ्ग्लभाषामाध्यमेन अपि ते अध्यापयन्ति। यथा सर्वप्रियानन्द इत्यादि जनाः सन्ति, तेषां भाषणानि श्रुत्वा अनेके जनाः चित्तशुद्धिं प्राप्नुवन्तः सन्ति। एवं चित्तशुद्धिरेव तत्र मुख्यरीत्या अपेक्षितमस्ति इति अत्र विषयः। अत्र अध्यायस्य उपसंहारो वा अथवा अध्यायस्य सारग्रहणं वा आगामिकक्षायां वयं पश्यामः। अनन्तरं च तत्र लघु अध्यायः एव, किञ्चिदिव अध्यायस्य सारं दृष्ट्वा प्रायः अनन्तर अध्याये अपि प्रवेशं करिष्यामः। एतावत्पर्यन्तं कश्चित् प्रश्नः वर्तते वा? धन्यवादः आचार्य। श्रीनिवासन्, प्रश्नाः न सन्ति। तर्हि अत्र विरमामः। हरिः ओं तत्सत्।